गुणवक्त्राद नमः, अघोरहदराद नमः, वामदेवमुख्याद नमः, सद्योजातमूर्तये नमः, हृदयाद नमः, शिरसे नमः, शिखाय नमः, कवचाद नमः, नेत्रेभ्यो नमः, अस्त्राद नमः, अद्यत्वां द्वितीयावरणे ॐ हां असिदाङ्गभैरवाद नमः, गुरुभैरवाद नमः, चण्डभैरवाद नमः, क्रोधनभैरवाद नमः, उन्मत्तभैरवाद नमः, कपालीशभैरवाद नमः, भीषणभैरवाद नमः, संहारभैरवाद नमः, अर्घ्यदत्वां तृतीयावरणे नन्दिने नमः, महाकालाद नमः, भृङ्गिने नमः, विनाडकाद नमः, दृढवाद नमः, देव्यै नमः, चण्डेशाद नमः, अर्घ्यदत्वां चतुर्थावरणे इन्द्राद नमः, अग्नये नमः, यमाद नमः, निरुदरे नमः, वरुणाद नमः, वायवे नमः, कुबेराद नमः, ईशानाद नमः, ब्रह्मणे नमः, विष्णवे नमः, अर्घ्यदत्वां पञ्चमावरणे वज्राद नमः, शक्तने नमः, दण्डाद नमः, खड्गाद नमः, पाशाद नमः, अङ्कुशाद नमः, गदाद नमः, त्रिशूलाद नमः, पद्माद नमः।